माधव महोदयः। आम्। नमो नमः प्रभुजी, नमो नमः। गुरुजी प्रणाम। अस्तु, तो कार्यक्रमस्य आरम्भः भवेत्। अस्तु, आम् आम् महोदय। नितेशजी प्रसन्नं। अस्तु, तो भारतीय ज्योतिष संस्थानत्वेन आयोज्यमाने अस्मिन् संस्कृतसप्ताहोत्सवे भवतां समेषां स्वागतमस्ति। अहं सर्वप्रथमं सन्तोषमहोदयम् आह्वयामि। भवान् गणेशवन्दनां करोतु। अस्ति वा? चेत् चिन्ता न, अहमेव करोमि। नितेश महोदय अस्ति, भवानेव करोतु गणेशवन्दनम्। आभार महोदय। संतोष कुमार मिश्र महोदय उपस्थितवान्। संतोष मिश्र महोदय। जी गुरुजी, सर्वेभ्यः नमो नमः। भवतः स्वागतम्। विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्दिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। प्रभु पूर्ण करो मनोकामना, प्रभु पूर्ण करो मनोकामना, देवालंबोदर गिरिजानंदन, देवालंबोदर गिरिजानंदन, प्रभु पूर्ण करो मनोकामना, प्रभु पूर्ण करो मनोकामना, देवालंबोदर गिरिजानंदन, देवालंबोदर गिरिजानंदन। तो सुख करता तो दुख हरता, तो सुख करता तो दुख हरता, विघ्न विनाशक गजानना, देवा विघ्न विनाशक गजानना, देवालंबोदर गिरिजानंदन, देवालंबोदर गिरिजानंदन। प्रभु पूर्ण करो मनोकामना, प्रभु पूर्ण करो मनोकामना, देवालंबोदर गिरिजानंदन, देवालंबोदर गिरिजानंदन। पाव में पैज बरुण जुन बाजे, पाव में पैज बरुण जुन बाजे, ऋण जुन बाजे छम छम बाजे, ऋण जुन बाजे छम छम बाजे, नृत्य करत है गजानना, देवा नृत्य करत गजानना, देवालंबोदर गिरिजानंदन, देवालंबोदर गिरिजानंदन। प्रभु पूर्ण करो मनोकामना, प्रभु पूर्ण करो मनोकामना, देवालंबोदर गिरिजानंदन, देवालंबोदर गिरिजानंदन। मोदक लाडो भोग लगत है, मोदक लाडो भोग लगत है, रुचि रुचि भोग लगाओ ना, देवा रुचि रुचि भोग लगाओ ना, देवालंबोदर गिरिजानंदन, देवालंबोदर गिरिजानंदन। प्रभु पूर्ण करो मनोकामना, प्रभु पूर्ण करो
मनोकामना देवालंबोदर गिरिजानंदन देवालंबोदर गिरिजानंदन प्रारंभे जी सर्वेभ्यः नमो नमः। महोदयस्य बहुशः धन्यवादः। स्वागतं स्वागतं शब्दः द्विधः भवितुं शक्यते। एकत्र तु उपसर्गेण सु आगतम्, अन्यच्च स्वशब्दः पश्चात् आगतं चेत् दीर्घः स्यात् स्वागतम्। अस्तु, तो स्वशब्दस्य अर्थः भवति आत्मीय। चेत् आत्मीयानां जनानाम् उपस्थिति यदा भवति चेत् मनमयूरः यदा गीतं गायति स एव स्वागतगीतं भवति। चेत् स्वागतगीतार्थम् अहं भूमिकामहोदयम् आह्वयामि। भवती स्वागतं प्रस्तौतु। नमो नमः सर्वेभ्यः। अहं भूमिका शर्मा नवम कक्षा पठामि। अद्य अहम् एक स्वागतगीतं प्रस्तुतुम् इच्छामि। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। गुरो गीर्वाणभाषाया त्वदीयं स्वागतं कुर्मः। गुरो गीर्वाणभाषायां त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। दिनं नो धन्यतमेतत् इयं मङ्गलमयी बेला। दिनं नो धन्यतमेतत् इयं मङ्गलमयी बेला। वयं यद्बालकायेते त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। न काचिद् भावना भक्ति न काचित् साधना शक्ति। न काचित् भावना भक्ति न काचित् साधना शक्ति। परं श्रद्धा सुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। किमधिकं ब्रूमहे श्रीमन् निवेदनमेतदेवैकम्। किमधिकं ब्रूमहे श्रीमन् निवेदनमेतदैवैकम्। न बाला विस्मृतिर्नेया त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। त्वदीयं स्वागतं कुर्मः। धन्यवादः। सुकण्ठेन भवत्याः अस्माकं सर्वेषां स्वागतं कृतं चेत् भवत्याः बहुशः धन्यवादः। अस्तु, चेत् अस्माकं संस्थानगीतमस्ति चेत् गीतार्थम् अहं वेदप्रकाशमहोदयम् आह्वयामि। भवान्
संस्थानगीतं प्रस्तौतु। वेदप्रकाश महोदय। मध्ये अस्ति न वा? अन्य कश्चिदपि अस्ति? अहं करोमि। अस्तु अस्तु, भवानेव करोतु। आम्। मनोज महोदय, म्यूट् अस्ति किम्? भगवान वो लिखा नहीं था, डिलीट हो गया मेरे से। 1 मिनट में अभी मंगवाता हूँ। कार्यक्रम अग्रे चालयतु महोदय। आमामाम्। तो अस्माकं मध्ये अतिथिवर्याः समुपस्थिताः? पृच्छामि अहम्। उपस्थितवन्तः? वस्तुतः अधुना न उपस्थितः, किञ्चित् सः अन्यस्मिन् कार्यक्रमे अस्ति महोदयः, अतः 10 निमेष विलम्बेन आगच्छति। अस्तु तावत् अस्तु। वयम् एकं गीतम् इत्यादि कर्तुं शक्नुमः। आमामाम्, यत् शोभनमेव अस्ति चेत् यस्यापि पार्श्वे अस्ति मनोज महोदयं प्रति प्रेषयतु स्वागतगीतं, संस्थानगीतम्। अस्तु चेत् अस्माकं यत् संस्थानगीतम् अस्ति सः अस्माकं गुरुवर्येण धीरजमहोदयेन कवित्वेन विरचितं। किमहं सम्यक् अस्मि? तेनैव कृतं? जी महोदय। अस्तु। अन्यः कश्चिदपि अस्ति चेत् सोऽपि कर्तुं शक्यते। हाँ, एषा अस्ति अस्माकं शिखा मिश्रा, एषा करोति गीतं किमपि। आमामां, शिखा महोदय। करोति। हरि ओं महोदय, अहम् एकं संस्कृतगीतं गायामि वा? नमः सर्वेभ्यः। अस्तु अस्तु। आम्। शक्तिसंवृतं युक्तिसंवृतं शक्तिसंवृतं
युक्तिसंवृतं शक्तियुक्तिसंवृतं भवतु भारतं शक्तियुक्तिसंवृतं भवतु भारतं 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 भवतु भारतं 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 भवतु भारतं शस्त्रधारकं शास्त्रधारकं शस्त्रधारकं शास्त्रधारकं शस्त्रशास्त्रधारकं भवतु भारतं शस्त्रशास्त्रधारकं भवतु भारतं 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 भवतु भारतं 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 भवतु भारतं रीतिसंस्कृतं नीतिसंस्कृतं रीतिसंस्कृतं नीतिसंस्कृतं रीतिनीतिसंस्कृतं भवतु भारतं रीतिनीतिसंस्कृतं भवतु भारतं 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 भवतु भारतं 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 भवतु भारतं कर्मनैष्ठिकं धर्मनैष्ठिकं कर्मनैष्ठिकं धर्मनैष्ठिकं कर्मधर्मनैष्ठिकं भवतु भारतं कर्मधर्मनैष्ठिकं भवतु भारतं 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 भवतु भारतं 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 भवतु भारतं भक्तिसाधकं मुक्तिसाधकं भक्तिसाधकं मुक्तिसाधकं भक्तिमुक्तिसाधकं भवतु भारतं भक्तिमुक्तिसाधकं भवतु भारतं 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 भवतु भारतं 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 भवतु भारतं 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 भवतु भारतं बहुशः धन्यवादाः नमः सर्वेभ्यः भवत्याः बहुशः धन्यवादः। अस्माकं मध्ये अहमपि किम् अहमपि महोदय शिखायाः गीतं कारयतु तावत्। शिखायाः अस्तु अस्तु प्रणाम महोदय सर्वेभ्यः नमो नमः अस्तु कारयतु। दया में देव दीनीषु दया दृष्टिः सदा देया प्रतिज्ञा दीन रक्षाया दयालो जातु नो येया मनुष्या मानवा भूत्वा इदानीं दानवा जाता तदेशा मूढता देशात् द्रुतं दूरे त्वया नीया दया मे देव दीनेषु दया दृष्टिः सदा देया प्रतिज्ञा दीन रक्षाया दयालो जातु नो हेया तदुपदेशामृतं त्यक्त्वा विपन्नो हन्तलोकोऽयं तदुद्धाराय चेतेषां प्रभो गीता पुनर्गेया दया मे देव दीनेषु दया दृष्टिः सदा देया प्रतिज्ञा दीन रक्षाया दयालो जातु नो हेया किमधिकं ब्रूमहे भगवन् विनीत प्रार्थनैकेयं यदि ते बालका स्वीया प्रभो नो विस्मृतं नीया
दया में देव दीनेषु दया दृष्टिः सदा देया प्रतिज्ञा दीन रक्षाया दयालो जातु मोहेया। धन्यवाद महोदय। भवत्याः बहुशः धन्यवादः। अस्तु, अस्माकं मध्ये अस्माकम् अतिथिवर्याः उपस्थिताः। एतत् सर्वेषां सौभाग्यमेव। भारतीयपरम्परा वर्तते अतिथि देवो भव। देवः इत्यस्य पदस्य विषये निरुक्तकारेण उक्तं देवो दानात् वा दीपनात् वा। देवः सः भवति य दानं करोति, यश्च दीप्तः अस्ति। तु अस्माकम् अतिथिवर्योऽपि संस्कृतिविषये दीप्तः, अन्यच्च संस्कृतार्थं समयस्य धनस्य स्वसामर्थ्यस्य दानं च करोति चेत् वास्तविकरूपेण देवतुल्येन विराजमानाः अस्माकम् अतिथिवर्याः। भवतां परिचयार्थम् अहम् आदरणीय दीनदयालमहोदयम् आह्वयामि। भवान् परिचयं कारयतु, स्वागतं च करोतु। नमो नमः सर्वेभ्यः। ध्वनिः आगच्छति? आम्, आयाति। वन्दे संस्कृतमातरम्, वन्दे गुरुपरम्पराम्। अद्य अत्यन्तं प्रमोदस्य अयं विषयः, यद्वयं पुनः अत्र ऑनलाइन माध्यमेन सर्वे संस्कृतसप्ताहस्य कार्यक्रमे समवेताः। अस्माकं यद् अद्यतनं संस्कृतसप्ताहस्य उद्घाटनसत्रमिदं वर्तते, तस्मिन् सत्रे अस्माकं गुरवः अस्माकं मध्ये समुपस्थिताः सन्ति। महोदयानां यद्यपि सुदीर्घः परिचयः वर्तते, किञ्चित् संक्षेपेण एव अहं महोदयानां परिचयं यः अस्माकं परम्परा अस्ति तदनुगुणं कारयामि। वस्तुतः कश्चित् सूर्यस्य परिचयः तु न कारयति, सर्वे स्वयमेव जानन्ति एव, तथापि यः परम्परा अस्माकम् अस्ति तां परम्पराम् अनुसर्तुम् अहं महोदयानां परिचयं कारयामि। अस्माकं मध्ये डॉक्टर रत्नेश त्रिवेदीवर्याः समुपस्थिताः। इमे महोदयाः अधुना अस्माकं संस्कृतभारती कर्णपुरप्रान्तस्य सहमन्त्री इति दायित्वं निर्वहन्ति। अथ च अस्माकं श्री वामदेव संस्कृतमहाविद्यालयः महर्षि वामदेव ऋषेः नगर्यां बांदा जनपदे महोदयः अधुना तत्र आचार्यपदे विराजते। महोदयः सर्वदा संस्कृताय कटिबद्धः भवति, संस्कृताय महोदयानां जीवनं वर्तते। अधुनापि महोदयः कस्मिंश्चित् संस्कृतसप्ताहस्य कार्यक्रमे एव तत्र व्यस्तः आसीत्। तत्र व्यस्ततायां सत्यामपि समयम् अस्माकं कृते महोदयैः कल्पितं। महोदयानाम् अहं वाक्पुष्पगुच्छेन प्रणतिवचनैश्च स्वागतं व्याहरामि। अथ च अस्माकम् अत्र संस्थानस्य ये खलु संस्थानस्य स्थापनां कृतवन्तः, अथ च तत्र अध्यक्षाः आचार्य अम्बिकेशवर्यः, तेषां विषये अपि वदामि। महोदयः वर्तमानसमये तत्र काशी हिंदू विश्वविद्यालये प्रायशः शोधं समाप्तिं यावत् महोदयानां गच्छति। तत्र पुनश्च सामाजिककार्यक्रमेषु सर्वदा अग्रगण्यः भवति। महोदयः अस्मिन् कार्यक्रमे स्वीयम् अमूल्यं समयं
तथा मनसा वाचा कर्मणा कार्यक्रमाय समर्पितः वर्तते। अन्यविध अपि अस्माकं संस्थानस्य विविध कार्यक्रमाः भवन्ति, यथा एतद् भारतीयज्योतिषसंस्थानेन समये समये बहुविध कार्यक्रमाः सञ्चाल्यते। तत्र एतद् छात्राणां कृते ज्योतिषकक्ष्याः, वास्तुकक्ष्याः, अथ च डिप्लोमा सर्टिफिकेट् इत्यादि यद् भवति तत्र भारतीयसेनायां तस्य अपि पाठ्यक्रमाः चलन्ति, तद् महोदयाः सञ्चालयन्ति। पुनश्च अस्माकम् एकः विशिष्टः कार्यक्रमः चलति, तत्र प्रतिभा प्रदर्शनम् इति नाम्ना। तत्र प्रत्येकस्मिन् तत्र मासस्य यद् मध्यरविवारद्वयं भवति, तत्र एषः कार्यक्रमः समायोज्यते। तत्र ये खलु सामाजिकाः सन्ति तेभ्यः विविधविधकार्यक्रमाः तत्र समायोज्यन्ते। पुनश्च संस्थानद्वारा अस्माकं संस्थानस्य एका पत्रिका अपि निर्मीयते। सम्प्रति सा वर्चुवल् इति पत्रिका अस्ति, तस्य अपि कार्यक्रमः। पुनश्च वर्षे एकवारं तत्र स्नेहमेलनम् इति कार्यक्रमः भवति। अस्मिन् वर्षे वाराणस्यामेव समायोजितः। पुनः तस्य गतवर्षे मिर्जापुर जनपदे एवं भिन्नभिन्नस्थानेषु तत्र समायोज्यते। पुनश्च होली मिलन महोत्सवः, अथ च अस्माकं स्वतन्त्रता दिवसः, संस्कृतदिवसः इत्यादि बहुविधकार्यक्रमाः संस्थानेन सञ्चाल्यन्ते। तत्र अस्माकं संस्थानस्य निदेशकवर्यः आचार्य धीरज दुबे वर्यः सम्प्रति ते साम्प्रतं नितरां व्यस्ताः एव भवन्ति, तथापि संस्थानस्य इदं सर्वमपि कार्यक्रमं ते पश्यन्तः भवन्ति। अस्माकं जमनिकायाः पृष्ठतः तेषां सर्वदा सहयोगः भवति। पुनश्च अस्माकं यः सञ्चालनगणः अस्ति, तत्र सुनीता सुयाल् महोदया भवतु, संगीता सुयाल् महोदया भवतु, अन्यथा सुनीता भगिनी भवतु, पुष्पा माताजी भवतु, अन्ये अपि अस्माकं ये कार्यकर्तारः सन्ति तेषामपि नितरां सहयोगः भवति। अत्र अस्माकं संस्थानस्य अन्यविध ये सामाजिकाः कार्यकर्तारः वेत्ताः सन्ति, तेषां सर्वेषामपि अहं संस्थानपक्षतः हार्दिकं स्वागतम्, अभिनन्दनं, वन्दनं च करोमि इति उक्त्वा एव अहं विरमयामि। धन्यवादाः। भवतां बहुशः धन्यवादः। तो भवद्भिः ज्ञातमेव चेत् इदानीम् अहम् अस्माकम् अतिथिवर्यं निवेदयामि। भवान् स्ववचनेन उद्बोधनेन अस्माकं मार्गदर्शनं करोतु। हरि ओम्। अखण्डं सच्चिदानन्दम् अवाङ्गमनसगोचरम् आत्मानम् अखिलाधारम् आश्रये भीष्टसिद्धये। प्रथमं तावत् सर्वाभ्यश्च संस्कृतसप्ताहस्य शुभकामाः मङ्गलकामाश्च मत्पक्षतः संघटनपक्षतश्च मामकीनः एव संघटनमिति। भारतीय ज्योतिष संस्थानमिति संघटनम् अस्माकं सर्वेषामिति परिचयवेलायाम् उक्तवन्तः महोदयाः यत् अस्माकम् अतिथिः वर्तते। अहं तु मन्ये यत् आतिथ्यत्वेन अहम् अत्र न उपस्थितोऽस्मि। मम एव संघटनमिति, मामकीनः एव संघटनं, मामकीनाः एव सर्वेषामस्ति। अतएव अस्माकमेव इतोपि अस्यां श्रृङ्खलायां तथापि अहं वदामि यत् एवं भूताः आचार्याः सन्ति। भारतीय ज्योतिष संस्थानमिति
संस्थानस्य अध्यक्ष पदम् अलङ्कुर्वाणाः सन्ति, आसीनाः सन्ति आचार्य अम्बिकेश महाभागाः। तेभ्यः अपि धन्यवादं वितनोमि। तेन कारणेन अत्र वयं सर्वेपि समुपस्थिताः देव निमित्तभूताः एव सन्ति। एवञ्च अस्यां श्रृङ्खलायाम् एव आचार्य धीरज महाभागाः सन्ति। ते महाभागाः अस्य संघटनस्य निदेशक इति पदं वर्तते। तस्मिन् पदे विद्यमानाः सन्ति, कार्य कुर्वाणाः सन्ति। तेभ्यः अपि कारणेन अद्य वयम् उपस्थिताः। तेभ्यः अपि धन्यवादं वितरामि। अस्मिन्नेव क्रमे अस्य कस्यापि संघटनस्य किम् अस्ति, यथा अस्माकं संस्कृत भारती इति संघटनं वर्तते। संघटनस्य प्राणभूतं तत्त्वं शिक्षण इति वर्तते, शिक्षणकार्यं। शिक्षणकार्यं ये पश्यन्तः सन्ति, अस्माकम् आचार्य दीनदयाल महाभागाः सन्ति। तेभ्यः महाभागेभ्यः अपि धन्यवादं वितीरयामि, वितनोमि च, यत् तेन कारणेन तेव सर्वेभ्यः त्रयाणां मूर्तीनामिति बारम्बारम् अभिनन्द्य, एवञ्च अस्मिन् एव क्रमे यथा कार्यनियत पूर्ववृत्तिः कारणम् इति नियमः वर्तते। अस्माकं शास्त्रे, न्यायशास्त्रे तर्कसङ्ग्रह इति नामक ग्रन्थः वर्तते। तस्मिन् ग्रन्थे मूले एव लिखितं वर्तते कार्यनियत पूर्ववृत्तिः कारणम्। अर्थात् कार्यस्य पूर्वं कारणं भवति। अहं तु मन्ये, अहं बारम्बारं वदामि सर्वत्रापि, कि कस्यापि कार्यस्य कार्यक्रमस्य वा प्राणभूताः सन्ति, ये संलग्नाः भवन्ति, एवं कार्यकर्तारः भवन्ति। एवं भूताः सन्ति सर्वेपि 19 संख्यकाः अत्र जनाः वर्तन्ते। ते तेषां वा सर्वासां सर्वेषां च अहं भूयो भूयो पौनः पुण्य धन्यवादं करोमि, यत् येन कारणेन वयं सर्वेपि समुपस्थिताः। इत्यनन्तरं भारतस्य प्रतिष्ठे द्वे, संस्कृतं संस्कृतिस्तथा। भवन्तः सर्वेपि जानन्ति एव, अस्माकं भारतस्य प्रतिष्ठा संस्कृति का वर्तते, संस्कृतं किं वर्तते। संस्कृतं नाम संस्कारः, संस्कृतं नाम परिमार्जितम् इति, परिमार्जितश्च वा। अस्माकं जीवनं येन कारणेन परिमार्जितो भवेत् इति। एवं भूतः अस्माकं प्राणमयी, अन्नमयी, दानमयी, येन कारणेन वयं जीवामः। अस्माकं तु वृत्ति, अस्माकं तु मम सेटिंग किञ्चित् सम्यक् नासीत्, सम्प्रति सम्यक् जातमिति। येन कारणेन वयं सर्वेपि समुपस्थिताः, विद्यमानाः, सर्वेपि सरस्वती समुपासकाः वयं स्मः। एवं भूतम् अस्माकं संस्कृतं संस्कृतमाता वर्तते। तां मातरं बारम्बारं प्रणमामि, येन कारणेन संस्कृत सप्ताहम् अभिलक्ष्य वयं सर्वेपि समुपस्थिताः। संस्कृत सप्ताहे अस्मिन् कार्यक्रमे च भवतां सर्वेषां बारम्बारं वावन्दीमि। एवं कथयामि यत् संस्कृतस्य वयं सर्वेपि सरस्वती समुपासकाः।
तो वयं किं कुर्मः संस्कृतनिमित्तं प्रथमं तावत् प्रश्नः उदेति संस्कृताय वयं किं कुर्मः किञ्च अस्माकं जीवनं किमर्थं कथं साफल्यं भवति कारणम् एवमस्ति वयं संस्कृतसम्भाषकाः चिन्तनं कुर्मः एकवारं प्रातः कालादेव अस्माकं जीवनम् एकं क्षणमपि संस्कृताय वर्तते न वा इति प्रश्नः किमद्य वयं संस्कृतकार्यं कुर्मः किम् अहं करोमि च अद्य अहं कृतवान् वा मया क्रियते च यदि क्रियते तो कथं क्रियते अकिंच क्रियते क्या कर रहा हूं एवं भूतः प्रश्नः समायाति सर्वेपि संस्कृत समुपासकाः सरस्वती पुत्राः एव सरस्वती मातृ कृपया एव वयम् अद्य विद्यमानाः अतएव अहं तु चिन्तयामि सर्वत्रापि चिन्तयामि एकवारं यदि प्रतिदिनं चिन्तनमेव कुर्मः अस्माकं संघटने एका पद्धतिः वर्तते अतएव वारं वारम् अस्माकं ये ज्येष्ठाः श्रेष्ठाः सन्ति ते वारं वारं कथयन्ति अस्माकं कृते कि किं भवन्तः एकवारं सप्ताहं पाक्षिकं वा मासं वा संस्कृतम् अभिलक्ष्य संघटनम् अभिलक्ष्य च किमपि भवन्तः किमपि कुर्वन्ति उपविशन्ति च वयं सर्वेपि तत्र मौनाः भवामः अतएव अहं भवतां पुरस्तात् समेषां पुरस्तात् वारं वारं करबद्ध प्रार्थनां करोमि प्रार्थयामि कि प्रथमं चिन्तनमेव कुर्मः यथा अस्माकं दैनन्दिनी वर्तते कराग्रे वसते लक्ष्मी इति तथा भूतः एव यदि वयं चिन्तनं कुर्मः चेत् किम् अहं संस्कृत मातुः कृते किं वयं कुर्मः संस्कृत प्रचारार्थ अस्माकं संघटने अनेकानि उपकरणानि अनेकविध उपायाः च सन्ति भवतां पुरस्तात् अहं किञ्चित् वच्मि कानि कानि उपकरणानि कानि कानि च नियमाः सन्ति एवम् अभिलक्ष्य किमपि कर्तुं शक्नुमः वयं यथा संस्कृत सप्ताहः सम्प्रति जायमानः वर्तते संस्कृत सप्ताहेऽस्मिन् किं कुत्रापि संस्कृत गीत प्रतियोगितां कर्तुम् अहं शक्नोमि एवञ्च किं भाषण प्रतियोगितां कर्तुम् अहम् इच्छामि किं करोमि कर्तुं शक्नोमि वा एवं विध प्रकल्पाः सन्ति भवतां पुरस्तात् अहं प्रस्तौमि किम् अहं नाटक प्रतियोगितां कर्तुं शक्नोमि भवन्तः लेखितुं शक्नुवन्ति एवं विध प्रकल्पाः सन्ति कर्तुं शक्यते अनेक विध प्रकल्पाः एवं भूताः उपायाः अत्र वर्तन्ते एकल अभिनय द्वारा संस्कृतं किं वयं कर्तुं शक्नुमः गीता श्लोक द्वारा संस्कृतं गीतायाः प्रचारः तो सर्वत्रापि तनि दृश्यते च भवन्तः जानन्ति एव यत् अस्माकं समाजे अस्माकीनाः सामाजिकाः ये सन्ति सर्वेपि गीतां जानन्ति किं वयं गीताम् अभिलक्ष्य किमपि कर्तुं शक्नुमः गीतायाः माध्यमेन भातु श्लोकोच्चारण गीता कंठस्थीकरण गीता बालाः सन्ति तेषामपि सर्वान् बालान् बालकान् वा संगृह्य गीता द्वारा संभाषण द्वारा संस्कृतं लेखन द्वारा संस्कृतं श्रुतलेखन द्वारा संस्कृतं वाचन प्रतियोगिता अंत्याक्षरी प्रतियोगिता च नृत्य प्रतियोगिता अहं वदामि
अहमपि किमपि कार्यं सम्यक्तया मया चिन्तितं यत् किमस्ति संस्कृतं प्रति जनाः न आगच्छन्ति। यदा अहं वदामि संस्कृत कि महोदय संस्कृतस्य कार्यमस्ति भवन्तः आगच्छन्तु, यदि 10 जनान् आवाहयामि तो जनद्वयमेव तत्र आगच्छन्ति, जनद्वयम् आगच्छति। अतएव वयं प्राणभूताः। किं भवति? प्राणः प्राणाय स्वाहा इति। इदं शरीरं संस्कृताय न इदं मम, इदं शरीरं संस्कृताय इदं न मम। यथा अस्माकं शरीरे मुखस्य प्राधान्यं भवति, मुखं व्याकरणं यथा वर्तते तथैव यथा मुखं शरीरस्य अंगानि सन्ति, सर्वेषु अंगेषु मुखं प्रधानमिति वर्तते। तथैव अस्माकं संस्कृतमपि एकः प्रश्नः कृतः समाजे, अस्माकमेव नगरे, कि आचार्य किमर्थं भवन्तः एतादृशं कार्यं करोति कि संस्कृतं प्रति जनाः एव न आगच्छन्ति, किमर्थं मिथ्या भाषणं करोति एवं भूताः। अहं तस्मिन्नेव दिने तस्य पुरस्तात् एव अहम् उक्तवान् यत् महोदय यथा भवतः शरीरे अनेकानि अंगानि सन्ति, परन्तु प्राधान्यं कस्य वर्तते? तेन उक्तं यत् मुखस्य प्राधान्यं। मया उक्तं तस्मिन्नेव दिने, महोदय तथैव अस्माकं संस्कृत मातुः प्राधान्यं सर्वत्रापि। अर्थात् यथा मुखम् एकमेव वर्तते तथापि प्राधान्यता वर्तते, तथैव अस्माकं संस्कृत अनेकाः भाषाः वर्तन्ते, तासु सर्वासु भाषासु अन्यतमा भाषा संस्कृत भाषा। अस्माकं संस्कृतं प्राणभूतम्। येन कारणेन अस्माकं शरीरस्य रक्षा प्राणवायुः वर्तते, तथैव अस्माकं देशस्य समाजस्य अस्माकं भारतीयाया संस्कृतिः वर्तते, तस्याः संस्कृतेः प्राणभूता अस्माकं संस्कृतमेव वर्तते इति मया उक्तं। तेन किञ्चित् सम्यक् जातं। तेन उक्तं साधु साधु आचार्यजी श्रीमद्भे उक्तम् इति। अस्मिन्नेव क्रमे मया उक्तं यत् अनेकविध प्रकल्पाः पुनः प्रकृतम् अनुसरामः। सामूहिक गीत प्रतियोगिता, नृत्य प्रतियोगिता, प्रश्न मंच प्रतियोगिता, वाद विवाद प्रतियोगिता एवं बहुधा कार्यक्रमाः संस्कृत सप्ताहे वयं कर्तुं शक्नुमः। श्लोकान्त्याक्षरी प्रतियोगिता, संस्कृत शोभा यात्रा इति प्रतियोगिता, शुभकामना। संप्रति किमस्ति व्हाट्सएप, फेसबुक, इंस्टाग्राम इत्यादि सोशल मीडिया समयः वर्तते संस्कृति। अनेन माध्यमेन कार्यं कर्तुं शुभकामना इत्यादयः। संस्कृत संगोष्ठी अद्य संपूर्ण नगरे इति, संपूर्ण बांदा इति जनपदः वर्तते, तस्मिन् जनपदे अद्य अहं 20 पोस्टर इति अर्थात 20-25 पोस्टर छात्रान् स्वीकृत्य अपने छात्रों को लेकर के मैंने मेन जो यहाँ के पॉइंट है बांदा नगर के, सब जगह मैंने विविध कार्यक्रमाः, संस्कृत सप्ताह शुभकामनाः, विविध कार्यक्रमाः, संघटनस्य विविध कार्यक्रमाः जायमानाः। संस्कृत भारती बांदा संस्कृत भारती कानपुर प्रांत द्वारा सर्वेभ्यः संस्कृत सप्ताहस्य शुभकामनाः, संस्कृत दिवसस्य च शुभकामनाः एवं भूताः पोस्टर सर्वत्रापि स्थापितवन्तः वयम्। अद्य गतदिनेपि अर्थात भाजपा कार्यालये, विकास भवने, तहसील इति यत्र सर्वत्रापि चतुष्पदे जिला विद्यालय निरीक्षकस्य कार्यालये, डिग्री कॉलेज इति महाविद्यालये सर्वत्रापि वयं स्थापितवन्तः अद्य अस्माकं नगरे एव। अनेन तत्र मम संपर्कसूत्रं तत्र वर्तते। अनेन माध्यमेन 10 जनानां
अद्य दूरवाणी आगता मम पार्श्वे 10 जनानां दूरवाणी आगता अनेन जनजागृतिः जाता भवन्तः यत्र तत्र सर्वत्रापि यस्मिन् यस्मिन् नगरे ग्रामे वा निवसन्ति सामान्यतया 100-150 रुपए का पोस्टर बन रहा है 150 रुपए का 3x5 का मैंने बनवाया है 25 पोस्टर बनवाया अब 3x5 का पोस्टर मैंने संपूर्ण बांदा नगर में उपनगर जितने हैं हमारे ब्लॉक में सब जगह पहुंचा दिया। इसका परिणाम ये हुआ कि हमारे संगठन को हमको लोग जानते नहीं थे। सबसे सरल उपाय है 100 रुपए आप खर्च करिए 150 एक व्यक्ति खर्च करे 5-5 2-2 जितने जिसकी श्रद्धा हो लगाइए आप सबसे सरल माध्यम है। देखिए आपके पास लोगों के फोन आना चालू हो जाएंगे आपके प्रति जन जागृति आ जाएगी आपको लोग जानने लगेंगे। इसलिए मैं आप सबसे निवेदन करता हूं थोड़ा सा मातृभाषा को भी अनुसरण करें। आप सबसे मैं यही निवेदन करता हूं कि आपने हमको इसी माध्यम से अनेक विध उपाय हैं हमारे संस्कृत सप्ताह मनाने के। मैंने अनेक प्रकल्प आपको लगभग 10 से 15 प्रकल्प उपाय बता भी दिया कि इस अनेन माध्यमेन इस माध्यम से हम कर सकते हैं अनेक प्रकार के कार्यक्रम। इन कार्यक्रमों को अभिलक्ष्य बना करके आप लोग सर्वत्र आप इस समाज में जाइए और उसको प्रचार। अभी सद्या संघ कार्यालय से मैं आ रहा हूं। संघ कार्यालय में आज हमने संस्कृत भारती बांदा द्वारा अभिषेक कार्यक्रम रखा हुआ था और वहां पर सामाजिक लोगों की संघ कार्यालय वर्तमान में सभी लोग आ जाते हैं। हम बुलाएंगे तो चाहे लोग नहीं आएंगे परंतु संघ कार्यालय में लोग आ जाते हैं। आरएसएस का आप लोग जो जानते होंगे वहां पर लगभग 25 से 30 लोग 40 लोग आ गए थे। यदि हम पर्सनल कहीं बुलाते तो ना आते। तो संघ कार्यालय में आज हम अभी अभिषेक चल रहा था तो संस्कृत भारती द्वारा अभिषेक कार्यक्रम उस कार्यक्रम में सभी को बुलाए सभी को थोड़ा सा संस्कृत में हम लोगों ने बच्चों को लिवा ले गए अपने स्कूल के संस्कृत से परिचय दिलाया। थोड़ा थोड़ा लोगों ने सुना समझा संगठन को जाना। संगठन को थोड़ा लोग जानते ही थे वो लोग। इस माध्यम से उनमें जागृति आई। लोगों ने कहा यार ये तो बहुत अच्छा प्रकल्प है बहुत अच्छी प्रक्रिया है। अभी तुरंत आपके कार्यक्रम के 1 मिनट पहले मैं घर प्रवेश किया हूं। मैं वहीं था लगभग 4 बजे से हमारा 8 बजे तक कार्यक्रम चला। बहुत अच्छा वो संदेश गया वहां संघ कार्यालय में। बड़े बड़े वरिष्ठ नगर के लोग आए हुए थे। तो इस माध्यम से आप लोग अनेक प्रकार के उपाय हैं। तो इस माध्यम से आप लोग सभी लोग संस्कृत माता की सेवा करिए और मेरी यही आप सबसे विनम्र स्मारय न तो शिक्षा है। मैं कहा करता हूं मैं आप लोगों को कोई शिक्षा नहीं दे रहा हूं क्योंकि हमसे बहुत बड़े लोग यहाँ सम्मिलित हैं हमसे बहुत ज्येष्ठ हैं श्रेष्ठ हैं और हमसे ज्यादा कार्य करने वाले हैं। इसलिए मैं सबको स्मरण हो सकता है कभी कभी मानवीय स्वभाव होता है कि हमको कोई चीज भूल जाती है तो मैं उसको मानता हूं कि मैं कोई शिक्षा नहीं दे रहा हूं आप लोगों को स्मरण करा रहा हूं। स्मारय न तो शिक्षा है। इसको अभिलक्ष्य कर करके चिंतन कर करके मैं आप सब लोगों ने मुझे बुलाया आप सब लोगों ने मुझे सुना। आप सभी लोग यहाँ पर अच्छे से तन्मय होकर के एक तानेन स्मरणम ध्यान में उच्यते एक तानेन अच्छे मन लगा करके आपने समय दिया और मुझको बुलाया इसके लिए क्योंकि अगली मीटिंग मेरी फिर पुनः है। इसलिए मैं आप सभी से क्षमा चाहता हूँ जल्दी क्योंकि शीघ्रता है मुझे। मेरी तुरंत 9 बजे से मीटिंग है। इस वजह से हमारी संगठन की संस्कृत भारती कानपुर प्रांत की बैठक है। यही संस्कृत सप्ताह को लेकर की ही बैठक है। इसलिए मैं अभी सब अंबिकेश जी को धीरज जी को दीनदयाल जी को अनेक जो यहाँ पर श्रेष्ठ ज्येष्ठ कार्यकर्ता और हमारे सब अपना संगठन है। ये भी भारतीय ज्योतिष संस्थानम क्या है हमारा संगठन है। मैं भी इसमें लगातार 4-5 साल से जुड़ा हुआ हूँ देख रहा हूँ समझ रहा हूँ। अपना संगठन है मेरा संगठन है। मैं कोई यहाँ आतिथ्य स्वीकार करने नहीं आया था। इसलिए आप सभी को पौना पुण्येन बारंबारम प्रसम कार्तज्ञम आधमरणम च वितनोमि इत्युक्ता एव धन्यवादम विज्ञाप्य अहं विरमामि। अस्तु महोदयस्य बहुशः धन्यवादः। अतिथिवर्येण एकं मन्त्रं प्रदत्तम् इदं शरीरं संस्कृताय इदं न मम। यदि एवं ध्येयं भविष्यति चेत्
निश्चितरूपेण संस्कृतभाषा जनभाषा भविष्यति। अतिथिवर्याणां धन्यवादार्थम् अहम् अध्यक्षमहोदयम् आह्वयामि। भवान् अत्र आगत्य धन्यवादं करोतु। धन्यवाद महोदयः। सर्वेभ्यो नमो नमः। प्रथमम् अहमस्माकं मुख्यातिथेः श्रीरत्नेश त्रिवेदी महोदयस्य स्वागतं कृत्वा तं सादरं प्रणम्य हृदयतः धन्यवादं ज्ञापयामि। अद्यतनस्य उद्घाटनसत्रस्य सञ्चालनं श्रीमाधववर्येण अतीव सुन्दररूपेण कृतम् अस्ति। तस्मै अपि अहं हार्दं धन्यवादं समर्पयामि। अयं संस्कृतसप्ताहमहोत्सवः सप्तदिनानि विभक्तः अस्ति, यस्य प्रतिदिनं विभिन्नाः प्रतियोगिताः आयोज्यन्ते। अस्मिन् उद्घाटनसत्रे सर्वेषां प्रतिभागिनां, सर्वेषां कार्यकर्तॄणां, सर्वेषां सञ्चालकानां, संयोजकानां च अहं हार्दं स्वागतम् अभिनन्दनं च करोमि। अद्य अस्माकं मुख्य अतिथि डॉक्टर रत्नेश त्रिवेदी महोदय वर्यः सन्ति। भवतः विषये एकं विशेषं व्यक्तम् अस्ति, दीनदयाल वर्य महोदयः, दीनदयाल वर्यः। ये सदा भवतः नाम स्मरन्ति, नाम जप कुर्वन्ति, भवतः चर्चां कुर्वन्ति च, तेषां कृते भवान् गुरुः एव अस्ति। एतत् अस्माकं महान् सौभाग्यम् अस्ति यत् वयम् अपि भवतः सान्निध्ये समुपविष्टाः स्मः। भवतः करकमलात् एषः संस्कृतमहोत्सवः उद्घाटितः। एषः अस्माकं गौरवस्य विषयः अस्ति। कृपया आशीर्वादं दत्तं यत् एषा संस्था संस्कृतस्य प्रचाराय प्रसाराय, भारतस्य प्राचीनविद्यायाः संरक्षणाय च स्वं महत्वपूर्णं योगदानं दातुं शक्नुयात्। महोदय, संस्कृत भाषा भारतवर्षस्य प्राचीनतमा भाषा अस्ति। एषा भाषा भारतीय संस्कृते आत्मा एव मन्यते। अस्यां भाषायाम् एव वेदाः, उपनिषद्, महाकाव्ये, पुराणानि तथा धर्मशास्त्राणि अपि लिखितानि। तस्याः संस्कृतभाषायाः पूजारूपेण, सेवारूपेण सर्वे कार्यकर्तारः सेवारूपेण अद्य संस्कृत महोत्सव मन्यन्ते। अतएव अहं सर्वेपि मुख्यातिथिवर्य सहित, संचालकवर्य सहित, समस्त कार्यकर्तॄणां, सर्वेषां संचालकानां, संयोजकानां धन्यवादः। अतएव च अहं हार्दं स्वागतम् अभिनन्दनं च करोमि। धन्यवाद महोदयः। बहुतः धन्यवादः महोदयस्य। इदानीं शान्तिपाठस्य समयः चेत् अस्माकं समयोऽपि भूत् चेत् सुनीता भगिनीम् आह्वयामि, शान्तिपाठं करोतु भवती। धन्यवाद महोदय। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमो नमः। पुनर्मिलामः। धन्यवाद। नमो नमः गुरुजी। अस्माकम् अत्र अग्रजः ओम दत्त महोदयः दरीदृश्यते। महोदयं सादरं प्रणमामि। नमो नमः महोदय। नमो नमः। अस्माकं भवतः कृपा अस्ति। नमो नमः। इदम् अद्यतनं यत् कार्यक्रमः अत्यन्तम् उत्तमः आसीत्। श्वस्तन कार्यक्रमाय सूचना अस्ति। जो प्रतिभागी जनाः सन्ति तेषां कृते 7:30 इत्युक्ते 7:30 बजे से
प्रतियोगिता